अर्थात् भगवान् गौतमबुद्धस्य जन्मदिवसः वर्तन्ते। अत एव तेषां जन्मदिवसोपलक्ष्ये कुमारभास्करवर्मा संस्कृतपुरातन अध्ययन विश्वविद्यालयस्य सर्वदर्शनविभागेन आयोजिताः शास्त्रमन्थनम् इत्यस्य अष्टोत्तरशतं व्याख्यानमालायाः दशमम् एकादशं च व्याख्यानमालां समायोजितवती। अत एव व्याख्यानमालायामस्मिन् मुख्यवक्तारूपेण निमन्त्रिताः केन्द्रीयसंस्कृतविश्वविद्यालयस्य एकलव्यपरिसरस्य सहायकाचार्याः आचार्याः मान्याः डॉक्टर उत्तम सिंह महाभागान् हार्दं स्वागतं निवेदयामि। पुनः च अस्माकं मध्ये विराजमानाः सन्ति अस्माकं कुमारभास्करवर्म संस्कृतपुराण अध्ययन विश्वविद्यालयस्य कुलगुरवः आचार्याः मान्याः प्रोफेसर प्रह्लादराज जोशी महावर्याः महाभागानपि हार्दं स्वागतं निवेदयामि। पुनः च अस्माकं मध्ये विराजमानाः सन्ति अस्माकं सर्वदर्शनविभागस्य विभागाध्यक्षाः मान्याः आचार्याः डॉक्टर रंजीत कुमार तिवारी महाभागान् अपि हार्दं स्वागतं निवेदयामि। पुनः च अस्माकं मध्ये विराजमानाः सन्ति अस्माकम् आचार्याः लोपामुद्रा गोस्वामी महाभागा वीराशास्त्री महाभागाः मयूरी वरकति महाभागा ऋतुपर्णा शर्मा महोदयाः पुनः च अन्ये आचार्याः मम अग्रजाः अनुजाः बान्धवान् च अस्य व्याख्यानमालायामस्मिन् हार्दं स्वागतं विहरामि। अस्य व्याख्यानमालायाः प्रारम्भः मङ्गलाचरणेन भवति। अत एव मङ्गलाचरणकरणार्थम् अहं स्वदर्शन विभागस्य उत्तमा छात्रा नमो नमः। रात्रो यथा मेघघनान्धकारे विद्युत्क्षणं दर्शयति प्रकाशं बुद्धानुभावेन तथा कदाचित् लोकस्य पुण्येषु मतिः क्षणं स्यात्। ॐ नमो बुद्धाय। धन्यवादाः अग्रजः। अद्य दशम एकादश व्याख्याने भगवतः बुद्धस्य जीवनदर्शनं तथा च बुद्धस्य विश्वशान्ति सन्देशस्य उपरि चर्चा भविष्यति। तदर्थम् अस्माकं मध्ये विराजमानाः सन्ति केन्द्रीयसंस्कृतविश्वविद्यालयस्य एकलव्यपरिसरस्य सहायकाचार्याः डॉक्टर उत्तम सिंह महावर्याः महोदयः बौद्धदर्शनस्य विद्वानः वर्तन्ते। पुनः च पाली भाषा साहित्ये अपि पंडिताः सन्ति। महोदयान् पुनः एकवारं हार्दं स्वागतं विहरामि। अद्य व्याख्यानद्वयं भविष्यति। प्रथमव्याख्यानं भवति भगवतः बुद्धस्य जीवनदर्शनं। द्वितीयव्याख्यानं वर्तन्ते भगवद्बुद्धस्य विश्वशान्ति सन्देशः। अधुना अहं प्रथमव्याख्यानस्य आरम्भं कर्तुं मान्याः आचार्याः डॉक्टर उत्तम सिंह महाभागान् सश्रद्धां निवेदयामि। महोदय भवतः ज्ञानवृष्टेः अस्मान्नपि सिक्तं करोति। हरि ओम्। मम ध्वनि आयाति? महोदय विधूत कल्पना जाल गंभीरोदारमुक्तये नमः समन्तगताय शरणत्युषे नमः सभाभ्यः सभापतिभ्यश्च। परम हर्षस्य विषयो अयं यत् अद्य बुद्ध पूर्णिमायाः दिवसे कुमार भास्कर बर्मन विश्वविद्यालयः नलवारी द्वारा बुद्ध जयंती उत्सवः परिपाल्यते। अवसरे अस्मिन् भगवतः बुद्धस्य जीवन दर्शनम् अवलम्ब्य किञ्चित् वक्तुम् इच्छामि। अत्र समुपस्थितान् सर्वान् प्रणम्य अहं भगवद्बुद्धस्य जीवन दर्शन विषये किञ्चित् अत्र विवक्ष्यामि। भगवतः बुद्धस्य बाल्यकाले
सिद्धार्थः इति नाम आसीत्। सिद्धा अर्थः यस्य यः सः सिद्धार्थः। सिद्धार्थस्य जन्म ईशा पूर्व 563 वर्षे लुम्बिनी ग्रामे शाक्यकुले अभूत्। इति शाक्यवंशीयाः आसन्। इक्ष्वाकु वंश आसीत्। पिता शुद्धोदनः कपिलवस्तुः गणराज्यस्य राजा आसीत्। अस्मात् राजकुमारः सिद्धार्थस्य बाल्यजीवनं सर्वविध सुख सौविध्यपूर्णम् आसीत्। तस्य लालनं पालनं च विमाता मौसी गौतमी कृतवती। कारणं यत् सिद्धार्थस्य जन्मोपरान्तमेव 7 दिनाभ्यन्तरे तस्य मातुः महामाया दिवङ्गता। पितुः शुद्धोदनः दैवज्ञान आहूतवान्, ज्योतिषान् आहूतवान् एवं च सिद्धार्थस्य जीवनं कीदृशं भविष्यति इति अपृच्छत्। दैवज्ञैः उक्तं यत् बालकः एषः चक्रवर्तिनः सम्राटः भविष्यति अथवा धर्मप्रवर्तकः साधुः भविष्यति। पितुः इच्छा आसीत् यत् सिद्धार्थः सम्राटः भवेत्। कोऽपि पितुः इच्छति, अवश्यमेव इच्छति यत् मम पुत्रः राजा भवेत्। तस्य विवाहः यशोधरा शाकेन अभूत्। एकः पुत्रः अपि जातः। तस्य नाम आसीत् राहुलः। तेन भोगसम्पन्नं राजकीयं जीवनं प्राप्य अपि तस्य अन्तःकरणे एकं महद् प्रश्नम् उद्भूतम्, यत् जीवने दुःखं किमर्थम् आयाति। भगवता बुद्धेन किञ्चित् दुःखं दृष्टं। तदनन्तरं तस्य मनसि आगतं यत् अस्य दुःखस्य कारणं किम् अस्ति। तेन 4 दृश्यानि दृष्टानि। तस्य हृदयं ते 4 दृश्यानि तानि कंपितवन्तः। 4 दृश्यानि आसन्। जरा अर्थात एकः वृद्धः पुरुषः दृष्टः, जरा पीडितः आसीत्। तं दृष्ट्वा बुद्धः ज्ञातवान् यत् काचित् जरा अपि भवति। पुनः व्याधि विषये परिचयं प्राप्तः। पुनः मृत्युः विषये ज्ञातवान्। एवं च 4थे दृश्ये सः एकं सन्यासिनं दृष्टवान्। एषा घटना तस्य सिद्धार्थस्य जीवनं परिवर्तितवती। ततः परं सः सत्यस्य अन्वेषणार्थं गृहं परित्यज्य वनं प्रति गतः। प्रसंगे अस्मिन् एकं श्लोकं बुद्धचरिते अश्वघोषेण लिखितं वर्तते। बुद्धचरितस्य पंचम सर्गे श्लोकमस्ति। स तथा विषयैर्विलोभ्यमानः शाक्यराजसूनुः न जगाम धृतिं न च शर्म लेभे सिंहः दिग्धविद्धा। यदा तस्य मनसि दुःख
दुःखानां कारणं ज्ञातुं न आगता सः विचलितः जातः। अत्र अश्वघोषेण तस्याः अवस्थायाः अत्र वर्णनं कृतं वर्तते। हिन्द्यां वदामि अस्य अर्थः। तो वह शाक्यराज सूनु सिद्धार्थ संसार के दुखों को जानकर उनके निवारण के लिए मार्ग अन्वेषण के लिए इस प्रकार बेचैन हो गया जैसे किसी शेर को तीर लग गया और वह गुस्से से तिलमिला उठा और तिलमिलाकर उस तीर मारने वाले का खात्मा करने के लिए जैसे बेचैन हो उठा। आज की परिस्थिति में यह श्लोक प्रासंगिक भी है। अभी आप देख रहे हैं भारत पाकिस्तान के बीच में जो है एक युद्ध जैसी स्थिति बनी हुई है, युद्ध चल रहा है। तो पाकिस्तान ने जो कायराना कृत्य किया उसका जवाब देने के लिए जैसे हमारी सेना और सभी देशवासी एकजुट होकर उसका प्रत्युत्तर देने के लिए सन्नद्ध हुए, तो वो स्थिति यहाँ दिखाई दे रही है कि जब बुद्ध के मन में उन दुख के कारणों को जानने के लिए इच्छा उत्पन्न होती है, तो वह एक तीर लगे हुए उस सिंह की तरह जो है छटपटा जाता है। उस कैसे उस माया जाल से बाहर निकल करके और वो जो है संसार के जो दुख हैं उनका निवारण खोज पाए। भगवता बुद्धेन बुद्ध पूर्णिमायाः दिने जनानां दुःखानां निदानार्थं गृहत्यागं कृतम्। एषा घटना महाविनिष्क्रमणम् इति नाम्ना ख्याता। अद्य बुद्धपूर्णिमा अस्ति। अवसरे अस्मिन् वयं भगवद्बुद्धस्य जन्मोत्सवस्य परिपालनं कुर्वन्तः स्मः। भगवत् बुद्धस्य जीवने पूर्णिमायाः विशेष महत्वम् अस्ति। जन्ममपि वैशाख पूर्णिमायाः दिने अभूत्, महा अभिनिष्क्रमणम् अपि वैशाख पूर्णिमायाः दिने अभवत्। एवं च महापरिनिर्वाणम् अपि वैशाख पूर्णिमा दिने एव अभूत्। महापरिनिर्वाणम् इत्युक्ते कैवल्यं मोक्षः। अस्मात् अद्य यः दिनः अस्ति तस्य विशिष्ट महत्व अस्ति। सत्यस्य अन्वेषणाय 6 वर्ष पर्यन्तं कठिनं तपः कृत्वा बोधिगया नामके स्थाने एकं पीपल वृक्षस्य अधः उपविष्टः ध्यानं कृत्वा सः बोधिं लब्धवान्। तो बोधि प्राप्तेः पूर्वं सिद्धार्थ इति नाम आसीत्। एवं च बोधि प्राप्त्यनन्तरं सिद्धार्थस्य नाम बुद्धः जातः। सः बोधिं लब्धवान्, सः सिद्धार्थः इदानीं बुद्धः अभवत्। यः जागरितः अस्ति स बुद्धः, ज्ञानं प्राप्तवान्। बोधि प्राप्त्यनन्तरं बुद्धः वाराणस्यां सारनाथं प्रति गत्वा, आम हरि ओम, मम ध्वनि आयाति न? आगच्छति महोदय, आगच्छति। आम हरि ओम। बोधि प्राप्त्यनन्तरं बुद्धः वाराणस्यां सारनाथं प्रति गत्वा तत्र मृगदाव नामके स्थाने प्रथमः उपदेशः दत्तः। तत्र बुद्धस्य ये 5 भिक्षवः तपस्या काले बुद्धेन साकं तत्र आसन्, तान्
भिक्षुवान् मिलित्वा संकल्य भगवद्बुद्धः प्रथमः उपदेशः दत्तः। ते सन्ति तपस्सु, भल्लिकः, कौण्डिल्यः, महामना इत्यादिना। पंचवर्गीय भिक्षवः ये आसन्। उपदेशे अस्मिन् भगवता बुद्धेन चत्वारि आर्य सत्यानाम् उल्लेखः कृतः। एवं च अयम् एव उपदेशः धर्मचक्र प्रवर्तनम् इति नाम्ना ख्यातः। ततः एव बौद्ध धर्मस्य प्रवर्तनं भगवता बुद्धेन कृतम्। एवं च तेषाम् अनुयायिनः बौद्ध नाम्ना ख्याताः। प्रथमे उपदेशे चत्वारि आर्य सत्यानां भगवता बुद्धेन तत्र उपदेशः दत्तः। तानि चत्वारि आर्य सत्यानि सन्ति दुःखं, समुदयः, दुःखस्य कारणं। भगवता बुद्धेन दृष्टं यत् संसारे अस्मिन् दुःखम् अस्ति। सर्वे जनाः दुःखेन पीडिताः सन्ति। कश्चित् प्राप्त्यानन्तरं दुःखी अस्ति, दुःखिनः अस्ति, एवं च कश्चित् अप्राप्तेः कारणात् दुःखिनः अस्ति। तो तस्य दुःखस्य समुदय अस्ति, अर्थात दुःखस्य कारणम् अस्ति। तो द्वितीयम् आर्य सत्यं भवति दुःख समुदय, अर्थात दुःखस्य कारणं। कारणं किं? तृष्णा। भगवता बुद्धेन बुद्धि प्राप्तेः अनुभूतं यत् दुःखस्य कारणं तृष्णा अस्ति। सा तृष्णा भवति काम तृष्णा, भवति तृष्णा, विभव तृष्णा च। तृष्णायाः कारणात् जनाः दुःखिनः भवन्ति। तस्य दुःखस्य निरोधम् अपि अस्ति। तृतीयम् आर्य सत्यं भवति दुःख निरोधः, अर्थात दुःखस्य उपायम्। दुःखं निरोधयितुं शक्यते, अस्य उपायः वर्तते। तो यत् द्वितीयम् आर्य सत्यम् अस्ति दुःख समुदय आर्य सत्यं, तत्र तृष्णायाः महत्वपूर्ण कार्यम् अस्ति। तस्याः तृष्णायाः कारणात् एव दुःखानां वृद्धिः भवति। अस्मिन् एव द्वितीय आर्य सत्ये भगवता बुद्धेन प्रतीत्य समुत्पादस्य अपि उपदेशः दत्तः। प्रतीत्य समुत्पादस्य 12 अंगानि भगवता बुद्धेन उक्तम्। तानि 12 अंगानि सन्ति अविद्या, संस्कार, विज्ञान, नामरूप, षडायतन, स्पर्श, वेदना, तृष्णा, उपादान, भव, जाति, जरा मरणं च। एवं च अस्याः अविद्यायाः कारणात् संस्कारः भवति। संस्कारस्य कारणात् विज्ञानं भवति। अनेन वर्तुलाकार रूपेण इदं प्रवहति। यदि एवं च अविद्यायाः कारणात् एव पुनः जन्म भवति, पुनर्जन्म भवति। चतुर्थम आर्य सत्यम अस्ति दुख निरोध गामिनी मार्ग प्रतिपदा आर्य सत्यः। एकं मार्गम् अस्ति, तस्य मार्गस्य अनुसरणं कृत्वा दुःखानां निरोधः भवितुं शक्यते। अस्य मध्यम मार्गम् इति नाम्ना अपि ख्याति वर्तते।
अस्य मध्यम मार्गस्य अष्टांगानि भवन्ति। ते सन्ति सम्यक् दृष्टिः, सम्यक् संकल्पः, सम्यक् वाणी, सम्यक् कर्मः, सम्यक् आजीविका, सम्यक् व्यायाम, सम्यक् समाधि च। सम्यक् शब्दस्य प्रयोगः वर्तते। अस्य अर्थ भवति यत् वयं यत् किमपि कुर्मः तत् विचार्य कुर्मः, एवं च स सम्यक् भवेत्, तत्र कापि त्रुटि न भवेत्। यदि वयं किमपि वदामश्चेत् तत् ईदृशं भवेत् यत् तेन वचनेन कस्यापि काचित् हानि न भवेत्, दृष्टि अपि सम्यक् भवेत्। तथैव सम्यक् स्मृति अस्ति सप्तम। अस्माकं मनसि या स्मृति भवेत् सा सुस्पष्टा भवेत्, सम्यक भवेत्। अर्थात अभी हम इसे जो है इस प्रकार से देख सकते हैं कि हम अच्छी बातों को याद रखें, बुरी बातों को भूल जाएं। हम कई बार हमारे छात्रों को जो है मोबाइल का उदाहरण देकर के बताते हैं कि जब हमारा मोबाइल हैंग हो जाता है तो हम क्या करते हैं, उसको जो है उसमें से कुछ मेमोरी में से कुछ डिलीट कर देते हैं। तो इसी प्रकार से जो हमारी मेमोरी है, जो स्मृति है, उसमें हम अच्छी बातों को याद रखें, बुरी बातों को भूल जाएं, तो अवश्य यानी कि पॉजिटिविटी हो, सदैव पॉजिटिव सोचें, अच्छी चीजों को याद रखें, बुरी चीजों को भूल जाएं। यही सम्यक स्मृति है। बुद्धेन कर्म करुणा इत्यस्यापि उपदेश दत्तः। ते जाति वर्ण लिंग भेदेन निराकृत्य सर्वेभ्य धर्मपथे गमनम समादिष्टम। तेनोक्तम अपदीपो भव। आत्मानं स्वयं स्वकीयेन कर्मेण स्वयमेव प्रकाशय। कर्मस्य महिमा अत्र वर्णिता अस्ति। तस्य दर्शनम अनुभव आधारितम अस्ति। प्रत्यक्ष ज्ञानम प्रज्ञा च तस्य मूलाधार अस्ति। बुद्धेन उक्तम अपि वर्तते परीक्ष विच्छवो ग्राह्यम मद्वचो नातु गौरवा। मम वचनान अपि परीक्षां कृत्वा स्वीकुर्वन्तु, न तु केवलं बुद्धेन उक्तम अस्मात् अनुकरणीयम् इत्थं न। तत्र परीक्षायाः उपदेशः भगवता बुद्धेन दत्तः। भगवतः बुद्धस्य जीवन दर्शनम् अद्यापि वर्तमान काले अपि अत्यन्तं प्रासंगिकम् अस्ति। एषः न केवलं धर्मः अपितु जीवन शैली अपि अस्ति। एषः अंतर्ज्ञानस्य समस्य समत्वस्य च पन्था अस्ति। वर्तमाने यत् युद्धं प्रचलितम् अस्ति भारत पाकिस्तान मध्ये, तस्य समाधान बुद्ध वचनेषु अस्ति। इसलिए कुछ स्लोगन भी लोग देते हैं कि युद्ध नहीं बुद्ध। बुद्धेन उक्तम वर्तते धम्मपद ग्रंथे यत् न हि वैरेण वैराणि सम्मन्तीद कुदाचनं अवैरेण च सम्मन्ति एष धम्मो सनातनो। वैर से वैर कभी शांत नहीं होता, अवैर से होगा। किसी एक को तो
उस वैर को भुलाना होगा। इसी प्रकार से एक और गाथा मैं बताना चाहूंगा कि अकोच्छिमं अवधिमं अजनी में आहासी में ये चतंग उपनह्यंती वेरंग तेसंग न सम्मति। तो वैर से वैर शांत नहीं होगा, और वैर किनका शांत नहीं होता है कि जो हमेशा मन में ये रखते हैं कि इसने मुझे अपशब्द कहा, इसने मुझे मारा, इसने मुझे जीत लिया, मुझे प्रतियोगिता में हरा दिया, इसने मेरा उपहास किया। ये हमारे जीवन में हमारे साथ घटता है, और इन चीजों को यदि हम हमेशा स्मरण में रखेंगे तो फिर हमारा वैर कभी शांत नहीं होगा। तो ये चतंग उपनयंती वेरंग तेसंग न सम्मति, जो इन चीजों को हमेशा दिमाग में बैठा करके रखते हैं, लेट गो नहीं करते हैं, भुलाते नहीं हैं, तो उनका वैर शांत नहीं होता। इस प्रकार से भगवान बुद्ध ने अपने उपदेशों में हमें एक मार्ग दिखाया है। मैं पाली भाषा में भगवान बुद्ध के उपदेशों को एक रचना के माध्यम से आप लोगों के सामने संक्षेप में प्रस्तुत करना चाहूंगा। बुद्धस्य दर्शनं, करुणा सागरो दुख निवारको, मध्यमग्गं येन निर्देशितं ते बुद्ध भगवन्तो यो हि प्रकटितं बुद्धानं दर्शनं, दुःखं दुःख समुदयो निरोधं मग्गो चत्तारि अरिय सच्चानीति, विनाणं वेदनापि संज्ञा संखार रूप दुख हेतुनो होन्ति, अहं एतं मं अन्यो परो राग विरागस्य कारणं समुदयो, मग्ग तत्तं संखार खनिकता राग विनाशं निरोध मोक्ष जयो, सम्मादिट्ठि चिंतनं सम्मा आजीवो कम्मन्तु होन्तु सम्मा, होतु वायामो कुशल कम्मेषु सति सम्मा समाधि सम्मा, अट्ठंगिको यं मग्गो बुद्धस्स संभवं होति एतेन निब्बानं, मध्यम मग्गो सुहदो मनुजस्स काय किलिठ तपं पमुखं, चित्तं कायो पंचेन्द्रियाणि विषया पंच गंधादि आयचनानि, पमाणं दुविहं पतच्छं अनुमितिं निविकप्प निभान्त अज्जतनं, तिविह लिंगे हि फलितं नाणं, अनुमान साधन विषयकं होति, केवलं इमे हि द्विहि माने हि सम्मानानं पि सिद्धं होति, इंद्रियमानसं निज संवेदनं योगी बोधन्ति पच्चखं चतुर्विधं, स्वार्थ परार्थ नाणं सदात्मकं अनुमितिनो एते युग विचारा, पटिच समुपादो दर्शयति संसारस्य छिन्न पवाहं, निचं न अत्थि दुःखमयन्ति अतारहितं बद्धुनो भावं, इह जीवो पटिपन्नो होति कारण कज धुरीहिं पतितं, भवस्य चक्कं वहति निचं चकमुत्तस्य मुक्ति सुनिश्चितं, चकमुत्तस्य मुक्ति सुनिश्चितं। तो ये भव चक्र तो ऐसे प्रवाहित रहता है, और जो इस भव चक्र से मुक्त हो जाता है उसके लिए जो है मुक्ति सुनिश्चित, उसकी मुक्ति सुनिश्चित है।
तो मुझे लगता है कि दूसरे वक्ता भी यहाँ व्याख्यान देंगे और हम उन गुरुजी का व्याख्यान सुनना चाहेंगे। मुझे यहाँ सर ने अवसर दिया, इसके लिए मैं विश्वविद्यालय के माननीय कुलपति जी एवं तिवारी सर और समस्त आयोजन मंडल का मैं हृदय से आभार व्यक्त करता हूँ। सभी को बुद्ध पूर्णिमा की पुनः हार्दिक बधाई। धन्यवादाः आचार्याः। भवान् अतीव सुष्ठुतया भगवद्बुद्धस्य जीवनदर्शनं वर्णितं। वयम् उपकृताः स्मः। पुनः च अस्माकं मध्ये विराजमानाः सन्ति द्वितीयव्याख्यानमालायाः मुख्यवक्तृत्वेन निमन्त्रिताः सम्पूर्णानन्द संस्कृतविश्वविद्यालयस्य तुलनात्मकधर्मदर्शनविभागस्य विभागाध्यक्षाः प्रोफेसर् हरिप्रसाद अधिकारी महाभागान् हार्दं स्वागतं निवेदयामि। महोदयः संस्कृतभाषायाः प्रचारप्रसाराय बहुवर्षेभ्यः कार्यं कुर्वन्तः सन्ति। महोदयः बौद्धदर्शनस्य ख्यातिलब्धाः पण्डिताः सन्ति। एते महाभागाः नागार्जुनस्य शून्यवादस्योपरि शोधकार्यं सम्पन्नः कृतवान् अस्ति। महोदयः शताधिकं शोधपत्राणां प्रकाशनं तथा च शताधिकं राष्ट्रीय अन्ताराष्ट्रीय आलोचनाचक्रेषु शोधपत्राणां वाचनं कृतवन्तः सन्ति। आचार्याणां पुनः एकवारं हार्दं स्वागतं व्याहरामि। अहं महाभागान् द्वितीयव्याख्यानमालां प्रारम्भं कर्तुम् अनुरुन्धे। आचार्याः कृपया सवचनैः अस्माकं मार्गदर्शनं करोतु इति। हरि ओम नमो नमः। प्रणम्यते गुरुजी। प्रणम्यते यानी अस्मि तथापि किंचित वक्तुम् इच्छामि। सुगतान् ससुतान् सधर्मकायान् प्रणिपत्यादरतो खिलांश्च वन्द्यान् सुगतात्मजसंवरावतारं कथयिष्यामि यथागमं समासात्। अनिरोधमनुत्पादम् अनुच्छेदमशाश्वतम् अनेकार्थमनानार्थम् अनागममनिर्गमम् यः प्रतीत्य समुत्पादं प्रपञ्चोपशमं शिवम् देशयामास सम्बुद्धस्तं वन्दे द्विपदाम्बरम्। कुमार भास्कर वर्म पुरातन अध्ययन संस्कृत विश्वविद्यालयस्य सम्माननीयाः कुलपति महोदयाः, इदानीमेव यस्य वक्तुः व्याख्यानं समजायत उत्तम सिंह महोदयाः तत्र नेटवर्क बाधायां सत्यामपि मया तेषां व्याख्यानं श्रुतं। धाराप्रवाहरूपेण तेषां व्याख्यानं समभवत्। एवं च संयोजकः रणजीत कुमार तिवारी महोदयः, संचालिका महोदया, अन्ये च कुमार भास्कर वर्म विश्वविद्यालयस्य सर्वेपि आचार्याः, श्रोता, महतः सौभाग्यस्य अयम् अवसरः यत् बुद्ध पूर्णिमायाः अवसरे अद्य ऑनलाइन माध्यमेनापि अद्य भगवतो बुद्धस्य विषये किञ्चित् वक्तुं शुभावसरं प्राप्तवान्। कार्यक्रमवशात् अहं यात्रायाम् अस्मि। यदि अहं वाराणस्यां भवामि तदा बहूनि व्याख्यानानि बुद्ध पूर्णिमा अवसरे भवन्ति स्म, प्रतिवर्षं भवन्ति स्म, परन्तु अस्मिन् वर्षे यात्रायाम् अस्मि। तथापि यात्रापि तथा विधा अस्ति, कोलाहलः प्रचलति।
कोलाहलपूर्णे अस्मिन् वातावरणेऽपि तत्र जनसङ्कुले वयं बुद्धस्मरणं कुर्मः। यतो हि बुद्ध जनसङ्कुले एव स्व उपदेशं दत्तवान्। गुहायां स्थित्वा यद्यपि तेन तत्त्वप्राप्तिः कृता, तदनन्तरं जनसमक्षं गत्वा उपदेशं दत्तवान्। बहुजनहिताय बहुजनसुखाय लोकानुकम्पाय बुद्धस्य उपदेशः तत्र विश्वस्मिन्नपि विश्वे प्रचलति। इसमें पूर्वतः आरभ्य ये बुद्धोपदेशाः प्रारब्धाः तेषाम् इदानीमपि प्रासंगिकता दृश्यते। इदानीमपि कोटिशो जना भारतवर्षे राष्ट्रान्तरेषु च बुद्धानां सन्देशम् आदाय स्वजीवनं शान्तिमयं सौख्यमयं सुखमयं कर्तुं चेष्टन्ते, चेष्टारता सन्ति। परोपकारार्थं, मैत्र्यार्थं, सहयोगार्थं, अहिंसार्थं, परस्पर सहयोगार्थं च यतन्ते, मानवतार्थं च यतन्ते। मानवता सेवा एव बुद्ध संदेशः वर्तते। यथा वैदिक धर्मे उच्यते सर्वे प्रपत्ते अधिकारिणो मता, तथैव बुद्ध धर्मे भी तस्य प्रयोगः कृतः। अत्ता हि अत्तनो नाथ को हि नाथ परोसिया। स्वस्य नाथ स्वयमेव वर्तते, उद्धरेत् आत्मनात्मानं। स्वयमेव स्वस्य उद्धार स्वेनैव करणीयः। मनोनिग्रह करणीयः, मनसा शुद्धि कार्या। मनोपुब्बंगमा धम्मा मनोसेष्ठा मनोमया। यावन् मनसा शुद्धिर्न जायते तावत् सर्वे उपायाः व्यर्था भविष्यन्ति। मनसा शुद्ध्या एव विश्व शांति भविष्यति, विश्व शांति भविष्यति। एवं च सम्यक दृष्टि, सम्यक वाक्, सम्यक संकल्प, सम्यक आजीव, सम्यक व्यायाम, सम्यक स्मृति, सम्यक स्मृति, सम्यक समाधि इति आर्य अष्टांगिक मार्ग रूपेण भगवता बुद्धेन तत्र सर्व सुलभः पन्थाः सर्वेषां कृते प्रदत्तः वर्तते। जनानां सर्वादौ सम्यक दृष्टि भवेत्। यदि अस्माकं दृष्टि सम्यक न भवति, दर्शनं सम्यक न भवति, तदा किमपि कार्यं कर्तुं न शक्यते। संकल्पः सम्यक न भवति, तदापि कार्य साफल्यं न भविष्यति। अस्माकं वाणी यदि सम्यक न भवति, वाणी अशुद्धा भवति, तर्हि अस्माकं उद्देश्य पूर्ति न भविष्यति। संकल्पः अपि अस्माकं शुद्धः भवेत्। सम्यक् कर्मान्त, अस्माकं कर्म अपि सम्यक् भवेत्, तस्य कर्मणः अन्तः अपि सम्यक् भवेत्। अस्माकं स्मृति अपि सम्यक् भवेत्, सम्यक् समाधि अपि भवेत्। अयं मार्गः भगवता बुद्धेन समाविष्कृतो वर्तते, आर्य अष्टांगिक मार्गः।
चत्वारि आर्य सत्यानि दुःखम अस्ति, दुःख कारणम अस्ति, दुःख निरोध अस्ति, दुःख निरोध मार्ग अस्ति, तस्य उपायः अस्ति। यथा सांख्य दर्शनेन दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ इति कृत्वा दुःख निवृत्त्यर्थम उपायः प्रतिपाद्यन्ते, तथैव भगवता बुद्धेन अपि दुःख निवृत्त्यर्थम एव सर्वेपि उपायाः प्रतिपादिताः। योग दर्शनम अपि तथैव करोति। वस्तुतः सर्वाणि भारतीय दर्शनानि तथैव कुर्वन्ति। बुद्ध दर्शनम अपि तथैव करोति। अतः बुद्ध दर्शनम अपि अस्माकं भारतीय दर्शनानां मध्ये एव स्थितम् एकं विशिष्टतमं दर्शनं वर्तते। तत् पृथक् नास्ति, तत् बाह्यं नास्ति, तस्य भारतीयत्वं वर्तते, तस्य शास्त्रीयत्वम् अपि वर्तते। यतोहि बुद्ध दर्शनम् आश्रित्य अस्माकं शास्त्रेषु खण्डनमण्डनानि जायन्ते, ब्रह्मसूत्रादौ न्यायशास्त्रादौ। तर्हि यदि शास्त्रीयत्वं न भवेत् तर्हि शास्त्रेषु कथं खण्डनमण्डनानि स्युः? अतः शास्त्रत्वम् अपि तस्य वर्तते। तच्छासनात् त्राणगुणाच्च शास्त्रम्। रणजीत महोदय मन्ये जानाति, स मूलमाध्यमिककारिकां पठितवान् स्यात्। तत्र माध्यमिकशास्त्रे तत्र उक्तम् आसीत्, यः शास्ति व क्लेशरिपून् शेषान् संत्रायते दुर्गतितो भवाच्च तच्छासनात् त्राणगुणाच्च शास्त्रम् एतद्द्वयं चान्यमतेषु नास्ति। शासनात् त्राणगुणाच्च शास्त्रम् भवति इति बुद्ध दर्शनस्य परिभाषा वर्तते। शास्त्र परिभाषा शास इति शासनम, त्रम इति त्राणम इति आचार्य चंद्रकीर्तिना उच्यते। एवं रूपेण बौद्ध दर्शने तत्र बहवः विचाराः वर्तन्ते। पालिमाश्रित्य, पाली शास्त्रमाश्रित्य उत्तम डॉक्टर उत्तम महोदयेन विशेषेण पाली शास्त्रमाश्रित्य इदानीं व्याख्यानं कृतं। तत्रापि बहवः विचाराः कृताः त्रिपिटके। अहमपि किञ्चित् दर्शनं कृतमस्मि। दर्शनस्य यः महान् ज्ञानसागरः अस्माकं पुरतः वर्तते, यदि तस्मिन् सागरे अवगाहनं कर्तुम् अवसरः अस्माभिः लभ्येत, विद्वद्भिः लभ्येत, विशेषेण छात्रैः लभ्येत, भारतीयैः जनैः लभ्येत, तर्हि एतत् महते कल्याणाय सर्वेषां कृते भवेत्। एवञ्च विश्वजनानाम् अपि कल्याणं भवेत्, विश्वशान्ते अपि। तत्र बहवः उपायाः परिकल्पिताः सन्ति। अहं तु एकदा अमेरिका देशं गतवान्, तत्र बुद्ध दर्शनम् अपि आश्रित्य व्याख्यानं कृतवान् केन्टुकी नगरे। तत्र श्रोतारः लब्धाः। तत्रापि जिज्ञासा बहवः सन्ति। अतः विश्वशान्त्यर्थं बुद्ध दर्शनस्य प्रासंगिकता इति भवद्भिः यः विषयः प्रकल्पितः, तत् अहम् अभिनन्दामि। कुलपति महोदयान् अपि अभिनन्दामि। यतोहि साम्प्रतिकी मम परिस्थिति अधिक व्याख्यानस्य न वर्तते। यतोहि ध्वनि प्रदूषणम् अपि जायते,
प्रातः कालात् एव यात्रा प्रचलन्ती वर्तते। रेलयानात् अवतीर्य अपरे याने वयम् आरूढाः। अतः तथापि रणजित महोदयस्य तत्र आदेशम् अनुसृत्य अहं किञ्चित् वक्ष्यामि इति अहं स्वीकृतवान्। य एव यथा भविष्यति तथा स्वकीयां वाणीं पावयितुं बुद्धदर्शने अस्मिन् वर्षे किमपि न जातं मम पक्षतः। अयं कलङ्कः मम जीवने न स्यात्। एतत् कलङ्क निवारणाय एव अहम् अत्र समुपस्थितः। एतत् मम साफल्यं जातम्। बुद्ध दर्शनस्य सारः वर्तते क्रीडन्तु मम कायेन हसन्तु विलसन्तु च। ततस्तेभ्यो मया कायः चिन्तया किं ममानया इति वदति बोधिसत्त्वः। एष कायः सर्वेभ्यः भूतेभ्यः समर्पितः। ततस्तेभ्यो मया कायः चिन्तया किं ममानया भूमिं छादयितुं सर्वं कुतश्चर्म भविष्यति। उपानश्चर्म मात्रेण छन्ना भवति मेदिनी। भूमिं छादयितुं सर्वं कुतश्चर्म भविष्यति। उपानश्चर्म मात्रेण छन्ना भवति मेदिनी। एवं च यस्य चित्तं सम्यक् नास्ति तस्य सर्वा क्रियाः निष्फला भवन्ति इत्यपि तत्र लिखितम्। पाली भाषायां लिखितम्। या शास्त्राणां गोपो गावं गणयन् परेषां। यह शास्त्राणि पठति परंतु तस्य आचरणं न करोति चेत् गोपो गावं गणयन् परेषां न भागवान् सामान्यस्य भवति इति उत्तम महोदय जानाति। उत्तमं वाक्यम् इदम्। बहुं पीछे संगीतां भाषमाणो न तक्करो होति नरो प्रमुख। गोपो व गावं गणयन् परेषां न भागवान सामान्यस्य होति। तर्हि अस्माभिः जीवने आचरणं करणीयं। तदेव बौद्ध दर्शनं वा भवेत् वेदांत शास्त्रं वा भवेत् किमपि भवेत् प्रतिफलितं भविष्यति। अस्माकं जीवनं धन्यं भविष्यति। एतदेव अस्यां बुद्ध पूर्णिमायां तत्र भवतां विदुषां समक्षं कुलपति महोदयानां समक्षं विनिवेद्य भगवतः बुद्धान् प्रति श्रद्धा वचांसि विनिवेद्य एवमेव रूपेण अस्माकं प्रवृत्ति शुभकर्मणि सर्वदा प्रवर्तताम् इति कामयमानः भवद्भिः अस्याम् अवस्थायामपि कश्चन अवसरः प्रदत्तः। अस्माकं ध्वनिः तत्र गता न वा भवद्भिः श्रुतं न वा इति अहं न वेदिमि। तथापि अहं विश्वासपूर्वकम् अत्र उक्तवान्। एतद् अव्यक्ते ध्वनि अवश्यं गतः वर्तते। अतः एभिरेव शब्दैः पुनरपि भवतः सर्वान् सादरम् अभिवाद्य विरमामि। जयतु भारतं, जयतु संस्कृतं। नमो बुद्धाय, नमः संघाय, नमो धर्माय, नमो नमः। धन्यवादाः आचार्याः। भवतः सरलशैल्याः व्याख्यानेन वयम् उपकृताः स्मः। भवान् मार्गे अस्ति तथापि अस्मान् समयं प्रदीयते, तथापि अस्मान् ज्ञानं प्रदीयते। भूरि भूरि धन्यवादाचार्याः। इदानीम् अस्माकं मध्ये विराजमानाः सन्ति अस्माकं कुमारभास्करवर्मा
विश्वविद्यालयस्य कुलगुरवः आचार्याः मान्याः प्रोफेसर् प्रह्लादरा जोशी महावर्याः। वस्तुतः तु आचार्यैः साहाय्येन विना एतत् कार्यक्रमं नैव सम्भवति। महोदयः सदैव अस्मान् प्रेरितवन्तः सन्ति। अतः मम अनुरुन्धे कृपया भवतः मुखारविन्दैः आशीर्वचनैः व्याख्यानमालायाः सौष्ठववर्धनं करोतु इति। सर्वेभ्यः नमस्काराः। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्य आस्यकमलगलितं वाङ्मयममृतं जगत्पिबति। नमस्सभायै। अद्य अष्टोत्तरशतव्याख्यानमालायां दशमं पुष्पं वयं योजितवन्तः। द्वयोः महानुभावयोः व्याख्यानम् अस्माभिः श्रुतं। तत्र विशेषरूपेण हरिप्रसाद अधिकारी महोदयः तत्स्वपि महान् क्लेशः यात्रायाम् अस्ति, क्लेशः अनुभूयते, तथापि अस्मासु दयमानः महोदयः अत्र आगत्य भगवतः बुद्धस्य विश्वशान्तिसन्देशः अत्र सूचितः अस्ति। वस्तुतः इदानीं समग्र जगति सर्वत्र युद्धभीतिः वर्तते। रशिया उक्रेन् वर्षत्रयात् तत्र युद्धम् अनुवर्तते। इस्रायेल् पैलेस्टैन् युद्धम् अनुवर्तते। अस्मिन् सन्दर्भे विश्वशान्तेः उपायाः के? बुद्धेन ये उपदेशाः दत्ताः तेषां विषये सुष्ठु महोदयेन तत्र प्रतिपादितं। महोदयस्य बुद्धदर्शने अधिकारः अस्ति। साधिकारं महोदयः अन्वर्थनामधेयः प्रसादरूपेण अद्य भगवतः हरेः प्रसादरूपेण स्वीयं व्याख्यानम् अत्र उपस्थापितमस्ति। अतः महोदयस्य कृते विशेषरूपेण अहं धन्यवादान् समर्पयामि विश्वविद्यालयपक्षतः। एवम् उत्तमसिंह महोदयः एकलव्यपरिसरे बौद्धदर्शनविभागे कार्यं करोति। महोदय अपि बुद्धस्य जीवनदर्शनविषये विशेषरूपेण अत्र उपन्यस्तम्। अतः तस्मै अपि अहं तत्र धन्यवादान् समर्पयामि। महतां वचनं श्रुत्वा वयं सर्वेपि आनन्दिताः। एवम् अग्रे अपि यदा तेषां समयः लभ्यते अवश्यमेव भौतिकरूपेण विश्वविद्यालयम् आगत्य अस्मान् अनुगृह्णन्ति इति सभामुखतः अहं प्रार्थयामि। एतदर्थं रणजित् तिवारी महोदयः अपि संसूच्यते। द्वयोः अपि एकवारम् आह्वानं विश्वविद्यालये भवेत्। इतोप्यधिकं यतः सर्वदर्शनविभागः अस्ति, बहवः नूतनविभागाः अस्माभिः आरब्धाः। हरिप्रसाद अधिकारी महोदयस्य पुरतः अहं निवेदयितुम् इच्छामि। वैदिकवेदविभागः, सर्वदर्शनविभागः एवं साहित्यविभागः इति विभागत्रयं पूर्वं तत्र आसन्। इदानीम् अस्माभिः व्याकरणविभागः, न्यायविभागः, मीमांसाविभागः, धर्मशास्त्रविभागः, पुराणेतिहासविभागः, योगविभागः एवम् आहत्य 9-10 संस्कृतविभागाः अस्माभिः अत्र स्थापिताः, आरब्धाः अपि। यस्मिन् अंडर् ग्राजुएट्, पोस्ट ग्राजुएट् एवं PhD पाठ्यक्रमाणाम् आरम्भः क्रियते। अतः एतत् सर्वं साक्षात्कर्तुं भवन्तः अवश्यमेव एकवारम् अत्र आगन्तव्यम् इति पुनः पुनः प्रार्थयामि। एवम् उत्तमसिंह महोदय अपि समीपे अस्ति, नातिदूरम् अस्ति। एकलव्यपरिसरः अस्माकं पूर्वोत्तरभागे एव अस्ति। अतः तं महोदयमपि पुनः एकवारं विश्वविद्यालयपक्षतः स्वागतं करोमि। अवश्यम् आगच्छन्तु। द्वयोः व्याख्यानेन अस्यां मालायां पुष्पद्वयम् अस्माभिः योजितम्। अतः एषा माला एवमेव अष्टोत्तरशतं शीघ्रातिशीघ्रं प्राप्नोतु। तत्समाप्य वयम् अष्टोत्तरसहस्र व्याख्यानमालायाः आरम्भं कुर्मः इति अत्र सर्वेभ्यः वन्दनानि समर्प्य विरमामि। धन्यवादः। धन्यवादाः आचार्याः। इदानीमस्ति धन्यवाद ज्ञापनं। धन्यवादज्ञापनाय अहं
सर्वदर्शन विभागस्य प्राक्तन छात्रा सुश्री सीमा वर्मन महोदयाम् अनुरुन्धे। सर्वेभ्यो नमो नमः। कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य सर्वदर्शन विभागेन सर्वदर्शन मन्थन परिषदेन च बुद्ध जयन्ती उत्सवस्य आयोजनं कृतवन्तः। कार्यक्रमे यस्मिन् उपस्थिताः मान्याः यशस्विनः कुलपतिवर्यः प्रोफेसर प्रह्लाद आर जोशी महोदयेभ्यः भूरिशः धन्यवादः वितनोमि। पुनः कार्यक्रमे यस्मिन् निर्दिष्टवक्तारूपेण उपस्थिताः अस्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्यपरिसरस्य बौद्धपारिविभागस्य सहायकाचार्यः मान्याः दार्शनिकाः वक्ताः बौद्धदार्शनिकाः च भूरिपरिश्रमाः डॉक्टर उत्तम सिंह महावर्येभ्यः मत्पक्षतः सर्वदर्शनमन्थनपरिषदपक्षतः भूरिशः धन्यवादः व्यहरामि। पुनः भगवद्बुद्धस्य विश्वशान्तिसन्देश इति विषयस्य निर्दिष्टवक्तारूपेण कार्यक्रमे यस्मिन् उपस्थिता अस्ति सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य बनारसी इत्यस्य तुलनात्मकधर्मदर्शनविभागस्य परमादरणीयाः वक्ताः दार्शनिकाः नौकाशास्त्रस्य विद्वांसः प्रोफेसर हरिप्रसाद अधिकारी महावर्येभ्यः कोटिशः धन्यवादः वितनोमि। पुनः अस्माकं सर्वदर्शन विभागस्य विभागाध्यक्षः मान्यः डॉक्टर रणजीत कुमार तिवारी महोदयेभ्यः भूरिशः धन्यवादः मत्पक्षतः अस्माकं सर्वदर्शनमन्थनपरिषदपक्षतः धन्यवादं वितनोमि। पुनः कार्यक्रमे यस्मिन् विभिन्नविभागस्य अध्यापकाः अध्यापिकाः च उपस्थिताः भूत्वा कार्यक्रमस्य उत्कर्षता साधितवन्तः। तेभ्यः सर्वेभ्यः एकतन्त्रेण भूरि भूरि धन्यवादः वितनोमि। कार्यक्रमस्य शुभारम्भे मङ्गलाचरणं कृतवती सर्वदर्शनविभागस्य चतुर्थषाण्मासिकस्य छात्राः तपस्विनी राजकुमारी। भगिन्यामपि मत्पक्षतः सर्वदर्शनमन्थनपरिषदपक्षतः सर्वदर्शनविभागपक्षतः हार्दं धन्यवादं वितनोमि। कार्यक्रममिदं सुचारुतया सञ्चालनं कृतवती सर्वदर्शनविभागस्य द्वितीयषाण्मासिकस्य छात्रा निशिता शर्मा। भगिन्यामपि भूरि भूरि धन्यवादः व्यहरामि। पुनः कार्यक्रमे यस्मिन् उपस्थिताः शोधछात्राः छात्राः तथा प्रत्यक्षपरोक्षरूपेण ये सहायकं कृतवन्तः तेभ्यः सर्वेभ्यः मत्पक्षतः सर्वदर्शनविभागपक्षतः सर्वदर्शनमन्थनपरिषदपक्षतः हार्दं धन्यवादं निवेदयामि। धन्यवादः। धन्यवादाः। सर्वेभ्यो धन्यवादाः। इदानीं कल्याणमन्त्रेण व्याख्यानमालायाः समापनं भविष्यति। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु भद्राणि भवन्तु, दुःखभाग् भवेत्। शान्ति। धन्यवादाः।